देवताभ्यो नमः स्थान देवताभ्यो नमः वास्तु देवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ऋषिभ्यो नमः सर्वेभ्यो नदीभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये नमः। जोड़ के प्रार्थना करेंगे। ओम सुमुखस्य एकदन्तस्य कपिलो गणकर्णकः लंबोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुः गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यापरे श्रेणयानभे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटैश्चैव विघ्नस्तस्य न जायते शुभं वरदं देवं सदा